उद्भूनाम् यक्षिदरेण पावितरेण सूरजस्य रश्मिभिः तस्याते पावितरापते पावितरापूतस्य यत्कामाः पुणे तच्छकेयम् आचम्य ॐ केशवाय नमः केशवो मां पुनातु ॐ नारायणाय नमः स्वाहा नारायणो मां पुनातु माधवाय नमः स्वाहा माधवो मां पुनातु ॐ गोविंदाय नमः हस्तौ प्रक्षाल्यो स्वस्ति तिलकाम हरिः ओम मा स्वस्ति न इन्द्रो वृद्धश्रावाः स्वस्ति न पूगा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु कङ्कणबन्धनाम् ॐ जदावदनान्दाक्षायण हिरण्यगोशतानेका यसुमानस्यमानाः तन्म आवदनामि शतशारदाय युगमाञ्जरदृष्टिरजथासम् हस्ते गन्धाकृत्पुष्पं गृहीत्वा भद्रसूक्तं पठेयुः हरिः ॐ मा भद्राङ्कारणेभिः शरेणुयामदेवा भद्रं पश्ये माक्षभिर्जाजतराः स्थिरैरङ्गैस्तिष्ठु वा पुंसस्तनो निर्व्यसे महि देवहि तञ्जदायुः शतमेन्नु शरदो अन्तिदेवा जतरा नश्चकराजरशन्तनु नाम मा पुत्रासो जतरा पितरो भवन्ति मानो मदियारि रिखतायुर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः विश्वे देवा आदितिः पञ्च जना आदितिर्जातमादितिर्जानतवम् द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजा